ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपत्ये यतः प्रवृत्तिः प्रसृता पुराणि ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणि ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणि Translation: Thereafter, one must seek that place from which, having gone, one never returns, and there surrender to that Supreme Personality of Godhead, from whom everything began and from whom everything has extended since time immemorial. Hare Krishna.